ஸ்ரீ குருபியோ நமக. அனைவருக்கும் நமஸ்காரம். இன்று வசந்த பஞ்சமி. ஒரு மாக மாசத்தின் சுக்ல பஞ்சமி ஆகிய வசந்த பஞ்சமி அன்றுதான் ஸ்ரீ சங்கர பகவத் பாதர் கைலாயத்திலிருந்து இங்கு வந்து சேர்ந்தார் என்பதாக ஐதீகம். அதனால் இந்த தினத்தில் உமாமகேஸ்வர ஸ்தோத்திரம் பாராயணம் செய்ய வேண்டும் அப்படின்னு சொல்லப்பட்டுள்ளது. ஸ்ரீ சங்கர பகவத் பாதர் யோக சக்தியால் கைலாயம் சென்றார். அங்கு சாம்ப பரமேஸ்வரன் அவருக்கு சந்திரமௌலீஸ்வரர் என்று அழைக்கத்தக்க யோக போக வர சித்தி முக்தி ஆகிய 5 ஸ்பட்டிக லிங்கங்களையும் சௌந்தர்ய லஹரி என்ற தலை சிறந்த தேவி ஸ்தோத்திரத்தையும் அருளினார். லோகத்திற்கு சர்வவித ஸ்ரேயஸும் ஏற்படும் பொருட்டு தினமும் மும்முறை பூஜிக்கும்படி உத்தரவிட்டார். அந்த லிங்கங்களுக்குள் யோகலிங்கமூர்த்தியை நமது காமகோட்டி ஆச்சாரியர்கள் தாமே தமது திருக்கரங்களால் அவ்வாறு பூஜிக்கிறார்கள். ஸ்ரீ பகவத்பாதர் மற்ற லிங்கங்களை கேதாரம், நேபாளம், துங்கபத்ரா சங்கமம், சிதம்பரம் ஆகிய கஷேத்திரங்களில் பிரதிஷ்டை செய்தார். இது சிவ ரகசியம், மார்க்கண்டேய சம்ஹிதை முதலிய அநேக பிரமாண நூல்களால் தெரிகிறது. இந்த மாக மாசத்தின் சுக்ல பஞ்சமியாகிய வசந்த பஞ்சமி என்றே சுவாமி நமக்கு வந்து சேர்ந்தார் என்பது ஸ்ரீமடத்து ஐதீகம். அதனால் இன்று ஸ்ரீமடத்தில் விசேஷ பூஜை நடைபெறுகிறது. நாமும் இந்த சுக்லபக்ஷ வசந்த பஞ்சமி தினத்தில் உமாமகேஸ்வர ஸ்தோத்திரம் பாராயணம் செய்யலாம். திருமணம் நடக்க வேண்டியவர்களுக்கு நல்ல வாழ்க்கை துணை அமைய, திருமணமான தம்பதிகளின் ஒற்றுமை மேலோங்க, நீண்ட ஆயுள் மற்றும் செல்வங்களை பெற துதிக்க வேண்டியது இந்த உமாமகேஸ்வர ஸ்தோத்திரம். இந்த ஸ்தோத்திரத்தை 3 வேளை தினமும் பாராயணம் செய்பவர்கள் சக்கல சௌபாகியங்களையும் பெற்று ஆயுள் ஆரோக்கியத்துடன் 100 ஆண்டுகள் வாழ்ந்து முடிவில் சிவலோகம் பெறுவர் அப்படின்னு இந்த ஸ்தோத்திரத்தோட பலஸ்ருதி சொல்றது. நம்ம ஸ்தோத்திரத்தை பார்க்கலாம். ஸ்ரீ உமாமகேஸ்வர ஸ்தோத்திரம். நம சிவாபியாம் நவயௌவனாபியாம் பரஸ்பராஸ்லிஷ்டவபுர்தராபியாம் நகேந்திர கன்யா விருஷகேதனாபியாம் நமோ நம சங்கர பார்வதீபியாம் நம சிவாபியாம் நவயௌவனாபியாம் பரஸ்பராஸ்லிஷ்டவபுர்தராபியாம் நகேந்திர கன்யா விருஷகேதனாபியாம் நமோ நம சங்கர பார்வதீபியாம் நம சிவாபியாம் சரசோத்சவாபியாம் நமஸ்கிருதாபீஷ்டவரப்ரதாபியாம் நாராயணேனார்ச்சித பாதுகாபியாம் நமோ நம சங்கர பார்வதீபியாம் நம சிவாபியாம் விருஷவாகனாபியாம் விரிஞ்சி விஷ்ணுவேந்திர சுபூஜிதாபியாம் விபூதி பாட்டீர விலேபனாபியாம் நமோ நம சங்கர பார்வதீபியாம் நம சிவாபியாம் ஜகதீஸ்வராபியாம் ஜகத்பதிப்யாம் ஜய விக்ரஹாபியாம் ஜம்பாரி முக்யைரபிவந்திதாபியாம் நமோ நம சங்கர பார்வதீபியாம் நம சிவாபியாம் பரமௌஷதாபியாம் பஞ்சாக்ஷரி பஞ்சரரஞ்சிதாபியாம் பிரபஞ்ச சிருஷ்டி ஸ்திதி சம்ஹிருதாபியாம் நமோ நம சங்கர பார்வதீபியாம் நம சிவாபியாம் அதிசுந்தராபியாம் அத்யந்தமாசக்த ஹிருதம்புஜாபியாம் அசேஷலோகைகஹிதங்கராபியாம் நமோ நம சங்கர பார்வதீபியாம் நம சிவாபியாம் கலிநாசனாபியாம் கங்கால கல்யாணவபுர்தராபியாம் கைலாச சைலஸ்தித தேவதாபியாம் நமோ நம சங்கர பார்வதீபியாம் நம சிவாபியாம் அசுபாபஹாபியாம் அசேஷ லோகைக விசேஷிதாபியாம் அகுண்டிதாபியாம் ஸ்மிருதி சம்ருதாபியாம் நமோ நம சங்கர பார்வதீபியாம் நம சிவாபியாம் ரதவாகனாபியாம் ரவீந்து வைஸ்வானரலோச்சனாபியாம் ராகாஷ சாங்காபமுகாம்புஜாபியாம் நமோ நம சங்கர பார்வதீபியாம் நம சிவாபியாம் ஜட்டிலந்தராபியாம் ஜராமிருதிப்யாம் ச விவர்ஜிதாபியாம் ஜனார்தனாப்ஜோத்பவ பூஜிதாபியாம் நமோ நம சங்கர பார்வதீபியாம் நம சிவாபியாம் விஷமீக்ஷணாபியாம் பில்வச்சதாமல்லிகதாமபிருத்யாம் சோபாவதி சாந்தவதீஸ்வராபியாம் நமோ நம சங்கர பார்வ पार्वतीभ्यां नमः शिवाभ्यां पशुपालकाभ्यां जगत्त्रयी रक्षणबद्धहृद्भ्यां समस्तदेवासुरपूजिताभ्यां नमो नमः शङ्कर पार्वतीभ्यां नमः शिवाभ्यां पशुपालकाभ्यां जगत्त्रयी रक्षणबद्धहृद्भ्यां समस्तदेवासुरपूजिताभ्यां नमो नमः शङ्कर पार्वतीभ्यां। स्तोत्रं त्रिसन्ध्यं शिवपार्वतीभ्यां भक्त्या पठेद्द्वादशकं नरो यः स सर्वसौभाग्यफलानि भुङ्क्ते शतायुरान्ते शिवलोकमेति शतायुरान्ते शिवलोकमेति शतायुरान्ते शिवलोकमेति। इति श्री उमामहेश्वरस्तोत्रं सम्पूर्णं। श्री गुरुभ्यो नमः। श्री सौन्दर्यलहरी श्लोकं 1 to 25। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराध्यां हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यः प्रभवति। तनीयां सम्पांसुं तव चरणपङ्केरुहभवं विरिञ्चिः सञ्चिन्वन् विरचयति लोकानविकलं वहत्येनं शौरिः कथमपि सहस्रेण शिरसां हरः संशुद्ध्यैनं भजति बसितो धूलनविधिम् अविद्यानाम् अन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्यस्तबकमकरन्दश्रुतिजरी दरिद्राणां चिन्तामणिगुणनिका जन्मजलदौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति। त्वदन्यः पाणिभ्याम् अभयवरदो दैवतगणः त्वमेका नैवासि प्रकटितवराभीत्यभिनया भयात्रातुं दातुं फलमपि च वाञ्छा समधिकं शरण्ये लोकानां तव हि चरणावेव निपुणौ हरिस्त्वामाराध्य प्रणतजनसौभाग्यजननीं पुराणारी भूत्वा पुररिपुमपि क्षोभमनयत् स्मरोऽपि त्वां नत्वा रतिनयनलेह्येन वपुषा मुनीनामप्यन्तः प्रभवति हि मोहाय महतां धनुः पौष्पं मौर्वी मधुकरमयी पञ्चविशिखाः वसन्तः सामन्तो मलयमरुदायो धनरतः तथाप्येकः सर्वं हिमगिरिसुते कामपि कृपाम् अपाङ्गाते लब्ध्वा जगदिदमनङ्गो विजयते। क्वणत्काञ्चीदामा करिकलभकुम्भस्तननता परीक्षीणा मध्ये परिणतशरच्चन्द्रवदना धनुर्बाणान् पाशं श्रिणिमपि ददाना करतलैः पुरस्तादास्तान्नः पुरमतितुराहो पुरुषिका सुधासिन्धोर्मध्ये सुरविटपि वाटी परिवृते मणिद्वीपे नीपो पवनवति चिन्तामणिगृहे शिवाकारे मञ्चे परमशिवपर्यङ्कनिलयां भजन्ति त्वां धन्याः कतिचन चिदानन्दलहरीं महीं मूलाधारे कमपि मणिपूरे हुतवहं। स्थितं स्वादिष्टाने हृदि मरुतमाकाशमुपरि मनोऽपि भ्रूमध्ये सकलमपि भित्त्वा कुलपतं सहस्रारे पद्मे सहरहसि पत्या विहरसे सुधाधारासारैः चरणयुगलान्तर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसां नायमहसः अवाप्य स्वां भूमिं भुजगणिभमद्युष्टवलयं स्वमात्मानं कृत्वा स्वपिशिकुलकुण्डे कुहरिणी चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भोः नवभिरपि मूलप्रकृतिभिः 44 वसुदलकलाश्रत्रिवलय त्रिरेकाभिः सार्धं तव शरणकोणाः परिणताः त्वदीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितुं कवीन्द्राः कल्पन्ते कथमपि विरिञ्चि प्रभृतयः यदा लोकौत्सुक्त्यात् अमरललनायान्ति मनसा तपोभिर्दुष्प्रापामपि गिरिशसायुज्य पदवीं नरं वर्षीयांसं नयनविरसं नर्म सुजडं तवापाङ्गा लोके पतितमनुधावन्ति शतशः गलद्वेणीबन्धाः कुचकलशविस्रस्तसिचया हठात्त्रुट्यत्काञ्च्यो विगलितदुकूला युवतयः क्षितौ 56 250 हुताशे 62 450 दिवि 32 मनसि च 64 ये मयूकास्तेषामप्युपरि तव पादाम्बुजयुगं शरज्योत्स्नाशुद्धां शशियुतजटाजूटमकुटां वरत्रासत्राण स्फटिकघटिका पुस्तककरां सकृन्नत्वा नत्वा कथमिव सतां सन्निदधते मधुक्षीरद्राक्षा मधुरि मधुरीणाः फणितयः कवीन्द्राणां चेतः कमलवनबालातपरुचिं भजन्ते ये सन्तः कतिचिदरुणामेव भवति विरिञ्चि प्रेयस्याः तरुणतरशृङ्गारलहरी गभीराभिर्वाग्भिः विदधति सतां रञ्जनममी सवित्रीभिर्वाचां शशिमणिशिलाभङ्गरुचिभिः वशिन्याद्याभिस्त्वां सह जननि सञ्चिन्तयति यः सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिर्वाग्देवी वदनकमलामोदमधुरैः तनुच्छायाभिस्ते तरुणतरणिश्रीसरणिभिः दिवं सर्वामुर्वीम् अरुणिमणिमग्नां स्मरति यः भवन्त्यस्यत्रस्यद्वनहरिणशालीननयनाः सहोर्वश्यावश्याः कति कति न गीर्वाणगणिकाः मुखं बिन्दुं कृत्वा कुचयुगमदस्तस्य तददः हरार्धं ध्यायेद्यो हरमहिषिते मन्मथकलां ससद्यः संक्षोभं नयति वनिता इत्यति लघु। त्रिलोकीमप्याशु भ्रमयति रवीन्द्रुस्तनयुगां किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसं हृदि त्वामादत्ते हिमकरशिलामूर्तिमिव यः ससर्पाणां दर्पं शमयति शकुन्तादिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधादारसिरया तटिल्लेका तन्वीं तपनशशिवैश्वानरमयीं निषन्नां षण्णामप्युपरि कमलानां तव कलां महापद्माटव्यां मृदितमलमायेन मनसा महान्तः पश्यन्तो ददति परमाह्लादलहरीं भवानि त्वं दासे मयि वितर दृष्टिं सकरुणा मिति स्तोतुं वाञ्छन् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निज सायुज्य पदवीं मुकुन्द ब्रह्मेन्द्रस्फुटमकुटनीराजितपदां त्वया कृत्वा वामं वपुरपरितृप्तेन मनसा शरीरादं शम्भोः अपरमपि शङ्के हृतमभूत् यदेतत्त्वद्रूपं सकलमरुणाभं त्रिनयनं कुचाभ्यामानम्रं कुटिलशशिचूडालमकुटं जगत्सूते दाता हरिरवति रुद्रक्षपयते तिरस्कुर्वन्नेतत् स्वमपि वपुरीशस्तिरयति सदा पूर्वः सर्वं तदिदमनुगृह्णाति च शिव सवाङ्यामालम्ब्य क्षणचलितयोर्भ्रूलतिकयोः त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भवेत् पूजा पूजा तव चरणयोर्या विरचिता तथा हि त्वत्पादोद्वहनमणिपीठस्य निकटे स्थिता ह्येते शश्वत् मुकुलितकरोत्तंसमकुटाः।